श्री विष्णु सहस्त्रनाम। ओम नमो भगवते वासुदेवाय नमः। ओम विश्वम विष्णु वसिष्ठकारो भूत भव्य भवत प्रभु भूत कृत भूत भ्रत भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परम गति अव्यय पुरुष साक्षी क्षेत्रज्ञो अक्षर एव च योगो योग विदाम नेता प्रधान पुरुषेश्वर नारसिंह वपु श्रीमान केशवः पुरुषोत्तमः शर्वः सर्वः शिवः स्थाणु भूताधि निधि अव्यय संभवो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभू शंभु आदित्य पुष्कराक्षो महाशिवनः अनादि निधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमर प्रभु विश्वकर्मा मनु स्वस्था स्थविष्ठः स्थवीरो ध्रुवः अग्राहा शाश्वतः कृष्णो लोहिताक्ष प्रदर्दनः प्रभुतः त्रिककुब धाम पवित्रं मंगलम परम ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधु शूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृति आत्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजा भवः अह संवत्सरो व्यालः प्रत्यह सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वाद्धि अच्युत्यः वृषाकपि अमेयात्मा सर्वयोग विनिश्रतः वशो वशो मनः सत्यः समात्मा संमितः समः अमोघः पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशीरा वभ्रु विश्वयोनि शुचि श्रवः अमृतः शाश्वतः स्थाणु वरारोहो महातपाः सर्वगः सर्वविद भानु विश्वक सेनो जनार्दनः वेदो वेदविद अव्यंगो वेदांगो वेदविद कविः लोकाक्ष सुराक्षयो धर्माक्षः कृताकृतः चतुरात्मा चतुर्विह चतुर्द्रष्टः चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसु उपेन्द्रो वामनः प्रांशु अमोघः शुचि ऊर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेदो वैद्य सदा योगी वीरहा माधवो मधु अति इंद्रियो महामायो महत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाधृति अनिर्देश्य वपो श्रीमान अमेयात्मा महाद्रिदृक् महिषवासो महीभर्ता श्रीनिवासः सत्तां गति अनिरुद्धः शुरानंदो गोविंदो गोविंदां पति मरीचि दमनो हंसः सुपर्णो भुज गोत्तमः हिरण्यनाभः शूतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंह स्तनदाता संधिमान स्थिरः अजो दुर्मर्षण शास्ता विश्रुतात्मा सुरारिहा गुरु गुरुत्तमो धामः सत्यः सत्य पराक्रमः निमिषो अनिमिषः स्त्रवि वाचपति उदारधी अग्रणी ग्रामणी श्रीमान न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात आवर्तनो निवृत्तात्मा संवत्तः संप्रमर्दनः अह संवर्तको वही अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृक् विश्वभुक् विभो सत्कर्ता सकृतः साधु जहिनो नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृत सूचि सिद्धार्थः सिद्ध संकल्पः सिद्धिदः सिद्धि साधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुति सागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूपः सिपिविष्टः प्रकाशनः ओजः तेजो धूतिधरः प्रकाश आत्मा प्रतापनः रिद्ध स्पष्टाक्षरो मंत्र चंद्राशु भास्कर धुति अमृतान सुधभवो भानु शशबिंदु सुरेश्वरः औषधम जगतः सेतु सत्यधर्म पराक्रमः भूत भव्य भवतनाथ पवनः पावनो अनलः कामः कामकृत कांतः कामः कामप्रदः प्रभु युगादि कृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित अनंतजित इष्टो विशिष्टः विशिष्टः शिखंडी नहुषो वृषः क्रोधः क्रोधकृत कर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्राणदो वाशवानुजः अपाम निधि निधिर शिष्टानां
अप्रमत्तः प्रतिष्ठितः स्कंदः स्कंदधरो धूर्यो वर्दो वायुवाहनः वसुदेवो बृहद्भानु आदिदेवः पुरंदरः अशोकः तारणः तारः शूरः शौरी जनीश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविंदाक्ष पद्मगर्भः शरीरभृत् महर्धि वृद्धो वृद्धात्मा महाक्षो गरुड़ ध्वजः अतुलः सर्भो भीमः सम्यज्ञो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीमान समिति जयः विक्षरो रोहितो मार्गो हेतु दामोदर शः महीधरो महाभागो वेगवान अमिताशनः उद्वः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्द्वि परमस्पष्टः तुष्टः पुष्टः सुभेक्षणः रामो विरामो वीरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविद्युत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रथु हिरण्यगर्भः शत्रुधनो व्यापतो वायुर्धोक्षजः ऋतु सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्व दक्षिणः विस्तारः स्थावरः स्थाणु प्रमाणं बीजव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विणः इष्टविष्ठो अभूर धर्म यूपो महामख नक्षत्र नेमि नक्षत्री क्षम क्षाम समीहनः यज्ञ इज्यो महजश्च क्रतुः सत्रम सत्तां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञान मुक्तमं सुव्रत सुमुख सूक्ष्म सुघोष सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैको कर्मकृत वत्सलो वत्सी रत्नगर्भो धनीश्वरः धर्मगुप्त धर्मकृत धर्मी सदक्षरम अक्षरम अविज्ञाता सहस्रांशो विधाता कृत लक्षणः गभस्ति नेमि संवत्सः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत गुरुः उत्तरो गोपतिर गोप्ता ज्ञानगम्य पुरातनः शरीर भूत भ्रतोक्ता कपिन्द्रो भूरि दक्षिणः सोमपो अमृततपः सोमः पुरुजितः पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशारः सात्वतां पति जीवो विनयिता साक्षी मुकुंदो अमित विक्रमः अम्भो निधिर तात्मा महोदधिशयो अंतकः अजो महारः स्वभावो जितामित्रः प्रमोदनः आनंदो नंदनो नंद सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपद स्थित दशाक्षयो महाशृंग कृतांतकृत महावराहो गोविंदः सुषेणः कन कांदगी गुहो गंभीरो गहनो गुप्तचक्र गदाधरः वेदा स्वांगो अजितः कृष्णो द्रणः संकर्षणो अच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान भगहानंदी वनमाली हला युद्धः आदित्यो ज्योतिरादित्यः सहिष्णुः गतिसत्तमः सुंधवा खंडपर शूरदारुणो द्रविणप्रदः दिवि स्पक शर्वद्रक व्यासो वाजपति अयोनिजः त्रिशामा सामगः शाम निर्वाणम भेषजम भीषक संन्यासकृत क्षमः शांतो निष्ठा शांति परायणम शुभांग शांतिदः दृष्ट्वा कुमुदः कुवलेशय गोहितो गोपतिर गोप्ता वृषभाक्षो वृषप्रिय अनिवर्ति निवृत्तात्मा संक्षेपात्मा क्षेमकृत शिव श्रीवत्स वक्षा श्रीवास श्रीपति श्रीमत्तां वरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधर श्रीकरः श्रेयः श्रीमान लोकत्रयाश्रयः स्वक्ष्य श्वंगः सतानंदो नंदिर्ज्योति गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छन्न संशयः उदीर्णः संवर्तः चतुर्निशः शाश्वत स्थिर भूषयो भूषणो भूतिर्विशोकः शोकनाशः अर्चिष्मानर्जितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रथिरतः प्रद्युम्न अमित विक्रमः
कालनेमिनिः वीरः शौरी सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्दैश्य वपु विष्णुः वीरो अनन्तो धनञ्जयः ब्रह्मणो ब्रह्मकृत ब्रह्मा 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर् महाञ्जय यज्वा महायज्ञो महाहवि स्तव्यः स्तवप्रिय श्रोतः स्तुति स्तोता रणप्रिय पूर्णः पुरइता पुण्यः पुण्यकीर्ति रनामयः मनोज वस्ति तीर्थकरो वसुरेता वशुप्रदः वशुप्रदो वासुदेवो वशुर्वशुमना हवि सद्गति सकृति सत्तां सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः शर्वासुनिलयो अनयः दर्पहा दर्पदो द्रप्तो दुर्धरो अथापराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्ति अमूर्तिमान अनेकमूर्तिर्व्यक्तः शतमूर्ति शताननः एको नैकः सवः कः किं यत् तत् पद्मनुत्तमं लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमांगो वरांगः चंदनांगदी वीरः विश्वमः शून्यो घृतासिर अचंचलः अमानी मानदो मान्य लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा दराधरः तेजोवृषो धृतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदा ग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भावः चतुर्वेद विदेकपात महासमावर्तो अनिवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा सुभांगो लोक सारंगः सुतंतु स्तंतु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः शुंदो रत्ननाभः सुलोचनः अर्को वाजसनः श्रृंगी जयतः सर्वबीज जयी सुवर्ण बिंदुरक्षोभ्य सर्ववागी स्वरश्वः महाहृतो महागर्तो महाभूतो महानिधः कुमुदः कुंदरः कुंदः पर्जन्यः पावनो अनिलः अमृतांशो अमृतवपु सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिन्न त्रुतापनः स्तनोग्रोदो औदुम्बरो अश्वत्थः चाणूरांध्र निषूदनः सहस्राशी सप्तजीव सप्तैधा सप्तवाहनः अमूर्ति रणघो अचिन्त्यो भयकृत भयनाशनः अणु बृहत् कृशः स्थूलो गुणभिन्न निर्गुणो महान् अधृतः स्वधृतः स्वायस्यः प्राङ्गवंशो वंशधरः भारभृत कथितो योगी योगीशः सर्वकामदः आश्रमः भ्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दंडो दमयिता दमः अपराजितः सर्वशहो नियतां नियमो यमः सत्ववान सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियहारो अर्ह प्रियकृत प्रीतिवर्धनः विहाय शक्तिर्ज्योतिः सुरुचिर हुत भुग विभु रविर्विरोचनः सूर्यः सविता रविलोचनः अनंतो हुत भुग भोक्ता सुखदो नैकजो अग्रजः अनिर्विणः सदामर्षि लोकधिष्ठान अद्भुतः सनात सनातमः कपिलः कपिर्व्यः स्तविष्टः स्वस्तिकृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुंडली चक्री विक्रम्य जित शासनः सप्ताधिक सप्तशः शिशिरः सर्वरिकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्धतमो विद भयः पुण्यश्रवण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुष्स्वप्न नाशनः वीरः रक्षणः शंतो जीवनः पर्यवस्थितः अनंतरूपो अनंतश्री जित मन्यु भयापः चतुरक्षरो गंभीरात्मा विदिशो व्याधिशो दिशः अनादिर भूर्भुवो लक्ष्मी सुवीरो रुचि रांगदः जननो जन जन्माधि भीमो भीम पराक्रमः आधार नीलयो धाता पुष्पहासः प्रजागरः उद्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनीलयः प्राणभृत् प्राणजीवनः तत्वं तत्वविदेकात्मा जन्म मृत्यु जरातिगः भूर्भवः स्वस्तिरुद्रकारः सविता
प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभूत यज्ञकृत यज्ञ यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह मन्नमनाद एव च आत्मयोनि स्वयं जातो व्याख्यानः साम गायनः देवकीनन्दनः स्पष्टा क्षितिशः पापनाशनः शङ्खभिनन्दकी चक्री शाङ्ग धन्वा गदाधरः रथाङ्गपाणि रक्षोभ्य सर्व प्रहरणायुद्धः सर्वप्रहरणायुद्ध ओम नमः इति वनमाली गदी शांगी संखी चक्री च नंदकी श्रीमान नारायणो विष्णु वासुदेव अभिरक्षतु। प्रिय भक्तों, यदि यह वीडियो आपको अच्छा लगा हो तो प्लीज़ वीडियो को लाइक करें, वीडियो को ज़्यादा से ज़्यादा शेयर करें तथा चैनल पर पहली बार आए हैं तो चैनल को सब्सक्राइब करना बिल्कुल भी ना भूलें। धन्यवाद।